क्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेषु विघ्नस्वराट् तेने ब्रह्मकृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा तान्नास्वेन सदा निरस्तकोकं सत्यं परं धीमहि धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु जगदं तावत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते त्रिगतभिः शुश्रूषभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखातमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि कावकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यन्प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयदयोतरवोऽभिनेदु तं सर्वबोधहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिल श्रुतिसारमेघम् अध्यात्मदीपमतितितीर्षदां तमोदं संसारिणां करुणयाक पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदे साङ्गपदक्रमोपनिषदैर्ध्यायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसो निपश्यन्ति यं योगिनो यस्यादं न विदुसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम भूतेर्बृहद्भिर्य इमा पुरो विभो निर्माय सेदे यतमूषु पूरुषः पुङ्क्ते गुणान् षोडशात्मकः सोऽलङ्कृशिष्टभज भगवान् भजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तावत्रय विनाशाय श्रीकृष्णाय वयं नमः। षष्ठस्कन्धः अथ प्रथमोऽध्यायः राजोवाच निवृत्तिमार्गकथित आदौ भगवता यदा क्रमयोगोपलब्धेन ब्रह्मणा यत्संसृति प्रवृत्तिलक्षणश्चैव त्रैगुण्यं विषयो मुनेः यौत्सावलीनप्रकृतिर्गुणः सर्गः पुनः पुनः अधर्मलक्षणानाना नरकाश्चानुवर्णिताः मन्वन्तरश्च व्याख्यात आद्यस्वायम्भुवो यदः प्रियप्रतोतानपदोपदोपं शस्तच्चरितानि च द्वीपवर्षसमुद्रादिर् धरामण्डलसंस्थानं भागलक्षणमानदः ज्योतिषां विवराणां च यदेदम् असृजद्विभुः अधुनेह महाभाग यदैव नरका नरः नानोग्रयादन्ना नेयात्तन्मे व्याख्यातुमर्हसि श्रीशुगवाच न चेदिहैवापच्चिदिं यदांसः कृतस्य कुर्यान्न उक्तिपाणिभिः ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिना मे भवदस्मिदज्ञयान्तनाः तस्मात् पुरैवाश्विह पापनिष्कृतौ यतेतमु मृत्योरपद्यात्मना दोषस्य दृष्ट्वा गुरुलाघवं यदा विषक्चिकित्सेत रुजां निदानवद्विद् राजोवाच दृष्टश्रुताभ्यां यत्पापं जानन्नप्यात्मनो हितं करोति भूयो विवशः प्रायश्चित्तमतो कथम् क्वचिन्निवर्तते भद्रात् क्वचिच्चरति तत्पुनः प्रायचित्तमतो पार्थं मन्ये कुञ्जरशौचवद् श्रीशुकवाच कर्मणा कर्मनिरहारो न ह्यान्दद्यधिगयिष्यते अविद्वदधिकारित्वात् प्रायचित्तं विमर्शनं नाश्नतपद्यमेवर्णं व्यादतो बिभवन्तिः एवं नियमकृद्राजन् शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण शमेन च दमेन च त्यागेन सत्यशौचाभ्यां यमेन नियमेन च देहवाग्बुद्धिजं धीर धर्मज्ञा श्रद्धयान्विताः शिवन्त्यकं महदभि वेणुगुल्ममिव नानला चेचित् केवलया भक्त्या वासुदेवपरायणा अकं कार्स्येन निहारमिव भास्करः न तदाख्यखवान् राजन् पूये दत्तव आदिभिः यदा कृष्णार्पितप्राण तत्पुरुषन्निषेवया श्रद्रीचीनो ह्ययं लोके पन्दाक्षेमो कुलोभयः सुशीला साधवो यत्र नारायणपरायणाः प्रायचित्तानि चीर्णानि नारायणपराङ्मुखं न निष्पुनन्ति राजेन्द्र सुराङ्कुम्भमिवापगाः सकृन्मनः कृष्णपदारविन्दयोर्निवेशितं तं गुणरागीयैरिह न देयमं पाशभृतश्च तद्भटान्
स्वप्नेऽपि पश्यन्ति हि जीर्णनिष्कृताः अत्र चोदाहरन्तीम् इतिहासं पुरातनं दूतानां विष्णुयमयोः संवादस्थं निबोध मे कान्यकुब्जे द्विजः कश्चिदासीपदि पदिरजामिळः नाम्ना नष्टसदाचारो दास्या संसर्गदूषितः वन्द्यक्षकैदवैश्चौर्यैर्गर्हितां वृत्तिमास्तितः ब्रह्मत्कुटुम्बम् अशुचिर् आर्यायतायमसदेहिनः एवं निवसतस्तस्य लालनानस्य तस्तुजान् कालोद्यगाङ्माहन् राजन् नष्टातिशीत्यायुषः समाः तस्य प्रभयसः पुत्राः दश तेषां तु योपमः बालो नारायणो नाम्ना पित्रो शब्दयिताभृशं सबद्धहृदयस्तस्मिन् नर्भगे कलभाषिणी निरीक्षमाणस्तल्लीलां मुमुदे जरढो भृशं भुञ्जानप्रबिबन् खादन् बालकस्नेहयन्द्रितः भोजयन् पाययन् मूढा न वेगागतमन्तकं स एवं वर्तमानोऽज्ञा मृत्युकाल उपस्थिते मदिं चकारतनये बाले नारायणाह्वये सपाशहस्तां स्त्रीं दृष्ट्वा पुरुषान् दृशदारुणान् वक्रतुण्डानुर्द्वरोम्ण आत्मानं नेतुमागतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयं प्लाविदेन स्वरेणोचैराजुहावाकुलेन्द्रियः निशम्य म्रियमाणस्य ब्रुवदो हरिकीर्तनं भर्तुनाम महाराज पार्षदासहसापदन् विकर्षदोऽन्तर्हृदया दासीपदिम् अजामिळम् यमप्रेष्यान् विष्णुदूत पारयामासुरोजसा ऊचुर्निषेवितास्तांस्ते वैवस्वतः केयूयं प्रतिषेधारो धर्मराजस्य शासनं कस्य वाकुद आयाताः कस्मादस्य निषेधता किं देवा उपदेवा वा यूयं किं सिद्धसत्तमाः सर्वे पद्मफलाक्षाक्षाः पीतकौशेयवाससः किरीटिनः कुण्डिनिनो रसत्पुष्करमालिनः सर्वे च नूत्नवयसः सर्वे च रुचतुर्भुजाः धनुर्निशङ्गासि गदां शङ्खचक्रभुजश्रियः दिशो विधिमिरालोकाः कुर्वन्तस्वेन रोजिषा किमर्थं धर्मपालस्य किङ्करानो निषेधत श्रीशुगोवाच इत्युक्ते यमदूतैः स तैर्वासुदेवोक्तकारिणः तान् प्रत्युच प्रहस्येदं मेघनिर्द्रादया गिरा विष्णुदूत ऊचुः यूयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूतधर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणं कथं स्विद्रियते दण्डः किं वास्यस्थानमीप्सितं दण्ड्या किं कारिणः सर्वे अहो स्वित् कदिचिन्नृणां यददूत ऊचुः वेदप्रहितो धर्मो यद्धर्मस्त्वद्विपर्ययः वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रुमा येन स्वाद्यात्मनि भाव रजः सत्त्वतमोमयाः गुणनामक्रियारूपैर्विभवन्ते यदा तमं सूर्याग्निकं मरुद्गावः सोमसन्ध्याहनीदिशः कंकुकलकालो धर्म इति ह्येतेद्यस्यः साक्षिणः एतैतद्धर्मो विज्ञातः स्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः सम्भवन्ति हि भद्राणि विपरीतानि चानकाः कारिणां गुणसङ्गोऽस्ति देहवानह्यकर्मकृत् येन यावान् यदा धर्मो वेगसमीहितः स एव तत्फलं भुङ्क्ते तदा तावत् अमुत्र वै यदेकदेव प्रवरासत् त्रैविध्यमुपलभ्यते भूतेषु गुणवैचित्रा तद्धान्यत्रानुमीयते वर्तमानो नयो कालो गुणाभिज्ञापको यदा एवं जन्मान्ययोरेध धर्माधर्मनिदर्शनं मनस्सैव पुरे देव पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवानजः यदाज्ञतमसा युक्त उपासक्ते व्यक्तमेव हि न वेदपूर्वमवरं नष्टजन्मस्मृतिस्तदा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदा च पञ्चभिः एकस्तु षोडशेन त्रीन् स्वयं सप्तदशोऽश्नुते तदेतच्छोडशकगलं लिङ्गं शक्तित्रयं हहत् दत्तेनु संसृतं पुंसि हर्षशोकभयार्दिकां देह्यज्ञोजितषड्वर्गो नेचन् कर्माणि कार्यते कोशकार इवात्मानं कर्माणश्चाद्यमुह्यति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्
कार्यदेह्यवशकर्म गुणैः स्वाभाविकैर्बलात् लब्ध्वा निमित्तम् अव्यक्तं व्यक्ताव्यक्तं भवत्युत यदा नोने यदा बीजं स्वभावेन बलीयसा एष प्रकृतिसंज्ञेन पुरुषस्य विपर्ययः आसीत् स एव न चिरादीर्षसङ्गाद्विलीयते अयं हि श्रुतसम्पन्नः शीलवृत्तगुणालयः धृतव्रतो मृदुर्दान्तः सत्यमान् मन्त्रविच्छुचिः गुरुवत्यत्तिथि वृद्धानां शुश्रूषुर्निरहङ्कृतः सर्वभूतसुहृत्साहुर्निधवाग्यनसूयकः एकदासो वनं यातः पितृसन्देशकृद्विजः आदाय तद आवृत्तः फलपुष्पः समित्कुशान् ददर्श कामिनं कश्चित् शूद्रं सह भुजिष्यदा पीत्वा च मधुरं मैरेयं मदाकूर्णितनेत्रया मत्तया विश्यदन्नीव व्यपेदं निरवत्रवम् कीडन्दम् अनुगायन्दम् असन्दम् अनयान्दिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भितां जगामाहृच्चयवशं सहसैव विमोहितः सम्पन्नात्मनात्मानं यावत् सत्त्वं यदाश्रुतं न शशाक समादातुं मनोमदनवेदितुं तन्निमित्तं स्म व्याजग्रहसग्रस्तो विचेतनः तामेव मनसा ध्यायन् स्वधर्माद्विररामः तामेव तोषयामास पित्रेणार्थेन यावदा ग्रामैर्मनोरमैः कामैः प्रसीदेद यदा तदा विप्रां स्वभार्यां प्रौढां कुले मकदिलम्बितां विससर्जाचिराल्पापः स्वैरिण्यापाङ्गविद्दधीः यस्ततश्चोपनिन्ये न्यायदो अध्यायदो धनं बबा बबारास्या कुडम्बिन्या कुडुम्बं मम दधीरदं यदसौ शास्त्रमुल्लङ्घ्य स्वैरचार्यार्यगर्हितः आवर्तदच्चिरं कालम् अखायुरशुचिर्मलात् तद एनं दण्डपाणेः सकाशं कृतकिल्बिषं नेष्यामो अकृतनिवेशं यत्र दण्डेन शुध्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिळोपाख्याने प्रथमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द